प्रणीतवान्। यदि संज्ञासूत्राणि अपेक्षितानि प्रायः एकस्मिन् अध्याये एकस्मिन् पादे तानि सूत्राणि भवन्ति। यदि णत्वम् अपेक्षितं तदा णत्वविधायकानि सूत्राणि एकस्मिन् प्रकरणे एव भवन्ति। किन्तु स च क्रमः क्लेशाय भवति इति कृत्वा भट्टोजिदीक्षिताः सिद्धान्तकौमुदीं रचितवन्तः। अतः अष्टाध्याय्यां यः क्रमः अस्ति स एव क्रमः इदानीं भवतां हस्ते यः ग्रन्थः अस्ति तस्मिन् ग्रन्थे नास्ति। तत्र प्रदर्शितक्रमः अन्यः, अत्र इदानीं दर्शितक्रमः अन्यः अस्ति। अत एव अष्टाध्यायी अपि भवतां पार्श्वे अस्तु इति कृत्वा प्रायः सूचना दत्ता सर्वेषां हस्ते अष्टाध्यायी अपि भवतु इति। प्रायः सर्वेषां सविधे अष्टाध्यायी अपि इदानीं स्यादिति अहं मन्ये। केषाञ्चित् हस्ते बहूनां हस्ते स्युः। लघुकौमुद्यां तु अयम् अष्टाध्यायक्रमः नाशितः। कुतः इति भाषणेन ज्ञातुं न शक्यते। अतः द्वित्रान् अवधीन् श्रुत्वा अनन्तरं वयं किमर्थम् एषः ग्रन्थकारः अष्टाध्यायी क्रमं विहाय इमं क्रमम् आश्रितवान् इति ज्ञातुं शक्नुमः। अतः भाषणेन तं विषयं बोधयितुमहं न इच्छामि। किन्तु अत्र एकः क्रमः दर्शितः भवति। यदा एकं सूत्रं प्रदर्श्यते तस्य सूत्रस्य पुरतः संख्या भवति। सा संख्या किं सूचयति? अष्टाध्याय्याः क्रमं सूचयति। तत्र पुस्तकम् उद्घाट्य पश्यन्तु। तत्र प्रथमं सूत्रं भवति हलन्त्यम् इति, अयुम् इति अस्ति आरम्भे। अनन्तरं च तत्र हलन्त्यम् इति पृष्ठसङ्ख्या सर्वैर्लब्धम्। अत्र यत्र सरस्वत्याः चित्रमस्ति तदनन्तरं तत्र द्वितीये पृष्ठे अत्र तु दशमं पृष्ठं तत्र हलन्त्यम् इति अस्ति सूत्रम्। अग्रे काचन संख्या तत्र दृश्यते। तत्र एकत्वमस्ति, प्रथमः अध्यायः इत्यर्थः। पुनः त्रित्वमस्ति, तृतीयः पादः इत्यर्थः। पुनः त्रित्वमस्ति, तृतीयं सूत्रम्। अतः प्रथमाध्याये तृतीये पादे तृतीयं सूत्रम् इत्यर्थः। हलन्त्यम् इति तु इदानीं येषां हस्ते अष्टाध्यायी अस्ति ते अष्टाध्यायीम् उद्घाट्य परिशीलयन्तु। तत्र इदं सूत्रं लभ्यते। प्रथमसूत्रम् इदं न इति। प्रथमाध्याये तृतीयपादे तृतीयं सूत्रम्। इदमेव पुस्तकं यदि सर्वेषां हस्ते स्यात् तदा पृष्ठसङ्ख्या अस्ति नवमं पृष्ठं स्यात्। इदमेव पुस्तकं तत्र हलन्त्यम् इति दृश्यते। आदावेव हलन्त्यम् इति पश्यन्तु। तत्र आरम्भः अस्ति, उपरि तत्र संख्या निर्दिष्टा भवति। अध्यायः प्रथमः, पादः तृतीयः इति। अतः अष्टाध्याय्यां हलन्त्यं पुस्तकान्तरं किं पुस्तकं दत्तम् इति न ज्ञायते।
अनन्तरं